नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। कोऽपि जटिलदुर्गत शोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। इदानीं सद्यः किं चलति? आदित्यादिमताधिकरणम्। आदित्यादिमतैश्च अंग उपपत्तेः खलु। ह्यः गोदोहनन्यायः इति आगतः खलु। तत्र वाक्यं न स्मृतम् इत्युक्तं। तत्र एवमस्ति, चमसेनापः प्रणयेत् गोदोहनेन पशुकामस्य इति वाक्यं वर्तते। तत्र दर्शपूर्णमासयागे यागाङ्गत्वेन अपां प्रणयनं कर्तव्यम्। अपां प्रणयनं नाम क्षीरस्य प्रणयनं कर्तव्यम्। तत्र प्रणयनं नाम इतस्ततः नयनम्। एवञ्च क्षीरस्य नयनकाले चमसेन अपः प्रणयेत् इति वर्तते। चमसेन नेतुं शक्यते अल्पं। गोदोहनेन पशुकामस्य इति। यदि सः पशुकामः तर्हि गोदोहनेन अपां प्रणयनं कर्तव्यं। गोदोहनं नाम पात्रविशेषः। पात्रविशेषेण अपां प्रणयनं कर्तव्यम् इति तत्र वर्तते। इदानीमत्र किं विहितं? तत्र अपां प्रणयनं यागाङ्गं। प्रणयनं यागाङ्गम्। एवञ्च प्रणयनोद्देशेन गोदोहनं विहितम् अधिकरणत्वेन। अपां प्रणयनस्य अधिकरणत्वेन गोदोहनं तत्र विहितं। गोदोहनं नाम तत्र द्रव्यविशेषमात्रम्। एवञ्च केवलस्य द्रव्यस्य फलजनकत्वं अप्रसिद्धं। मीमांसकाः नाङ्गीकुर्वन्ति। मीमांसकाः इति न, क्रियायाः फलजनकत्वं स्यात्। केवल द्रव्यविशेषस्य पूर्वसिद्धस्य फलजनकत्वं वक्तुं न शक्यते, अपूर्वजनकत्वम्। अतः अपां प्रणयनरूपव्यापारद्वारा गोदोहनं फलजनकम् इति वक्तव्यम्। इदञ्च अपां प्रणयनं दर्शपूर्णमासाङ्गम् इति कृत्वा दर्शपूर्णमासाधिकृतस्यैव अत्र अपां प्रणयने अधिकारः। तथा अपां प्रणयनं यः करोति सः एव गोदोहनेन पशुं प्राप्तुं शक्नोति। अवगतं? नाम दर्शपूर्णमासाधिकृतस्यैव अत्र गोदोहने अधिकारः सम्भवति। एवञ्च प्रकृतेपि यागादिषु अधिकृतस्यैव एतादृश यागाङ्गभूत उद्गीतोपासनादिषु अधिकारः इति वक्तव्यम्। एवञ्च इदानीं कस्य प्राधान्यम् आगच्छति? यागाङ्गस्य प्राधान्यम् आगच्छति। यथा तत्र अपां प्रणयनस्य प्राधान्यं, तद्वत् प्रकृते उद्गीतस्य प्राधान्यम्। उद्गीतस्य प्राधान्यात् उद्गीतस्यैव उपास्यत्वं वक्तव्यम्। अतः आदित्यादिदृष्ट्या उद्गीतस्य उपासनम् इति तत्र गोदोहनन्यायेन अधिकृताधिकारम् उक्त्वा एवम् अन्वयः कर्तुं शक्यते। तथा अन्वयः कर्तव्यः। अवगतः खलु गोदोहनन्यायः? इदानीम् अग्रे गच्छामः। एवञ्च अत्र अंगेष्वेव अनङ्गदृष्टिः इति सिद्धान्तश्चलति खलु। तत्र पूर्वपक्षिणा किञ्चित् पृष्टं पूर्वं, लोकेषु पञ्चविधं सामोपासीता इति। लोकेषु इति सप्तमी श्रूयते। सप्तम्या अधिकरणत्वं प्रतीयते। एवञ्च लोकेषु अधिकरणेषु
सामोपासना सामदृष्ट्या लोकस्य उपासना लोकानाम् उपासना इत्येव खलु प्रतीयते एवञ्च अनङ्गभूतेषु लोकेषु अङ्गभूतानां साम्नां दृष्टिः कर्तव्या इति अवगम्यते इति पूर्वपक्षिणा पृष्टम् तत्र एवं वदन्ति आचार्याः तथा लोकेषु पञ्चविधं सामोपासीता इति यद्यपि सप्तमी निर्दिष्टा सप्तमी निर्दिष्टाः लोकाः यद्यपि तथापि साम्नेव ते अध्यस्य साम्नि एव ते अध्यस्येरन् द्वितीया निर्देशेन साम्नः उपास्यत्वावगमात् सम्यक् तत्र सप्तमी निर्देशात् अधिकरणत्वं प्रतीयते भवतु नाम किन्तु अत्र उपास्यत्वं द्वितीया विभक्त्या स्पष्टम् अवगम्यते इदानीम् उपासना नाम सविषयकः पदार्थः कश्चन एवञ्च सविषयकपदार्थस्य प्रथमं कस्य आकाङ्क्षा भवति सविषयकपदार्थश्रवणमात्रेण विषयाकाङ्क्षा भवति खलु सर्वत्र इदानीं घटः इत्युक्तौ कुत्र अस्ति घटः इति अधिकरणाकाङ्क्षा भवेन्नाम किन्तु ज्ञानम् इत्युक्तौ किं विषयकं ज्ञानम् इच्छा किं विषयिणी इच्छा इति सविषयकपदार्थश्रवणे प्रथमतः विषयाकाङ्क्षा एव भवति एवञ्च विषयाकाङ्क्षायां तत्र उपास्यत्वेन साम अन्वेति यतः लोकेषु पञ्चविधं साम उपासीत इति द्वितीया विभक्त्या साम्नः निर्देशात् उपास्यत्वेन तस्यैव अन्वयः एवञ्च साम्नः उपास्यत्वात् तत्रैव लोकदृष्टिः कर्तव्या इति अनन्तरं पार्ष्ठिकबोधः इत्युच्यते खलु नाम प्राप्तविवेकन्यायः इत्यादिकं वदन्ति नाम तत्र उपास्यत्वम् आगतम् अतः अत्र लोकेषु इत्यत्र किञ्चित् व्यत्ययः कर्तव्यः लोकदृष्टिषु नाम लोकदृष्टौ सामोपासना इति वक्तव्यं तथा किञ्चित् व्यत्ययं कृत्वा तथापि साम्नि एव ते अध्यस्येरन् ते नाम लोकाः अध्यस्येरन् कुतः द्वितीया निर्देशेन साम्नः उपास्यत्वावगमात् सामनिः लोकेषु अध्यस्यमानेषु साम लोकात्मना उपासितं भवति अन्यथा पुनः लोकाः सामात्मना उपासिताः स्युः सम्यक् इदानीं लोकदृष्ट्या सामोपासनं चेत् साम उपासितं भवति यदि सामदृष्ट्या लोकोपासनं तर्हि लोकानाम् उपासनम् इति भवति सामोपासनं न भवति तद् लोकोपासनं भवति किन्तु लोकेषु उपासीता इत्येव उक्तं लोकम् उपासीता लोकान् उपासीता इति वा तत्र नोक्तं साम उपासीता इत्येव वर्तते अतः साम्नः एव उपास्यत्वावगमात् लोकदृष्ट्या साम्नः एव उपासनं युक्तम् एतेन एतद् गायत्रं प्राणेषु प्रोतम् इत्यादि व्याख्यातम् एतद् गायत्रं प्राणेषु प्रोतम् इत्यत्रापि प्राणेषु इत्यत्र दृष्टिवाचकत्वं वक्तव्यं तत्र गायत्रम् उपासीत प्राणेषु नाम प्राणेषु दृष्टिषु प्राणरूपदृष्टिषु गायत्रसाम्नः उपासना कर्तव्या इत्येव इत्यादि व्याख्यातम् यत्रापि तुल्यः द्वितीया निर्देशः अथ खल्वमुमादित्यं सप्तविधं सामोपासीत इति तत्रापि समस्तस्य खलु साम्न उपासनं साधु इति तु पञ्चविधस्य अथ सप्तविधस्य इति च साम्नः एव उपास्यत्वोपक्रमात् तस्मिन्नेव आदित्याद्यध्यासः भवतु अस्माभिः आदावेव चिन्तितं य एवासौ तपति तम् उद्गीतम् उपासीत यः असौ तपति तम् आदित्यम् उद्गीतम् उपासीत इति उभयत्र द्वितीया श्रूयते अत्र अथ खलु अमुम् आदित्यं सप्तविधं साम उपासीत अथ खलु अमुम् आदित्यं सप्तविधं सामोपासीत इति वाक्यान्तरं वर्तते अत्र पश्यतु अमुम् आदित्यं सप्तविधं साम उपासीत इति उभयत्र द्वितीया निर्देशः वर्तते तर्हि कस्य उपास्यत्वम् अत्र इत्युक्तौ उपक्रमे कः वर्तते इति द्रष्टव्यं तत्र य एवासु तपति तमुद्गीतम् उपासीत इत्यत्र अस्माभिः चिन्तितम् ओमित्येतदक्षरमुद्गीतम् उपासीत तस्योपव्याख्यानम् इति उपक्रमे वर्तते उद्गीतावयवस्य ओङ्कारस्यैव उपासना उपक्रान्ता अतः अत्र
आदित्यदृष्ट्या उद्गीतस्यैव उपासना इति य एवासौ तपति तमुद्गीतम् उपासीत इत्यत्र वाक्ये अस्माभिः निर्णयः कृतः खलु। तद्वदेव प्रकृतेऽपि अथ खल्वमुमादित्यं सप्तविधं सामोपासीत इत्यत्रापि उपक्रमे किमस्ति इति द्रष्टव्यम्। तत्रापि समस्तस्य खलु साम्नः उपासनं साधु, साम्नः उपासनं साधु, समस्तस्य साम्नः उपासनं साधु भवति इति उपक्रमे वर्तते। तदनन्तरं पुनः इति तु पञ्चविधस्य साम्नः, इति तु सप्तविधस्य साम्नः इति साम्नः एव उपासना पुनः पौनःपुन्येन तत्र उक्ता उपक्रमे। साम्नः एव उपासना तत्र पौनःपुन्येन यतः उक्तम्, अतः अत्र साम्नः एव आदित्यदृष्ट्या उपासना इति निश्चयः कर्तव्यः भवति। तस्मिन्नेव आदित्याद्यध्यासः एतस्मादेव च साम्नः उपास्यत्वावगमात्। पृथ्वी हिंकारः इत्यादि निर्देश विपर्ययेपि हिंकारादिष्वेव पृथिव्यादि दृष्टिः। इदानीम् अत्र अन्यः एकः अन्यदेकं वाक्यं वर्तते पृथिवी हिंकारः इति। तत्र पृथिवी शब्दः प्रथमं श्रूयते, तदनन्तरं हिंकार शब्दः श्रूयते। तत्र आदित्यो ब्रह्मेत्यादेशः इत्यत्र आदित्य शब्दस्य मुख्यार्थत्वं, ब्रह्म शब्दस्य ब्रह्मदृष्टिपरत्वम्, एवञ्च ब्रह्मदृष्ट्या आदित्योपासना इति पूर्वाधिकरणे यदुक्तं तद्वदेव प्रकृतेऽपि पृथिवी हिंकारः इत्यत्र अनङ्गभूतायाः पृथिव्याः उपास्यत्वं, तदनन्तरं श्रूयमाण हिंकारदृष्टेः तत्र अध्यासः इति पूर्वम् उक्तं खलु। तदपि नास्ति, यतः उक्तयुक्तिभिः अङ्गे अनङ्गदृष्टिः कर्तव्या इति अवगम्यते। एवञ्च यत्र तु वैदिकं कारणं किञ्चित् नोपलभ्यते तत्रैव अन्यः न्यायः आदरणीयः भवतु। अत्र लौकिको न्यायः इत्यपि नास्ति, उपक्रमाधिकरणन्यायः इत्यादिकं कदा भवति, यत्र तु निर्णयः कर्तुं न शक्यते। अत्र तु अङ्गे अनङ्गदृष्टिः इति निर्णीतमिति कृत्वा पृथ्वी हिंकारः इति उपदेशविपर्ययेपि हिंकारे पृथिवीदृष्टेः अध्यासः इत्येव वक्तव्यं, न तु पृथिव्यां हिंकारदृष्ट्यध्यासः इत्यादि निर्देशविपर्ययेपि हिंकारादिष्वेव पृथिव्यादिदृष्टिः। तस्मात् अनङ्गाश्रयाः आदित्यादिमतयः अङ्गेषु उद्गीतादिषु क्षिप्येरन् इति सिद्धम्। सम्यक् अधिकरणम् अवगतं खलु, स्पष्टमस्ति? आचार्य। अग्रे गच्छामः। तत्र हिंकार इत्युक्ते तत्र साम्नि इदानीं सामगानविषये एव एताः उपासनाः श्रूयन्ते आधिक्येन। तत्र उद्गीतः इति यथा साम्नि एकः भागः, हिंकारोऽपि साम्नि एकः भागः वर्तते। तत्र हिम् इति वदन्ति मध्ये, सामगानविषये मध्ये वदन्ति अयं हिंकारः इति। तत्र यागे बाहुल्येन प्रयोगः, विशेषप्रयोगाः अपि भवन्ति। अस्माकम् अध्ययनवेलायां हिंकारबाहुल्यं न भवति, नाम सर्वत्र साम्नि हिंकारो न भवति, किन्तु यागे प्रयोगकाले तु हिंकारं योजयित्वा तत्र सामगानं कर्तव्यं भवति। तत्र हिंकारे पृथिवीदृष्टिः कर्तव्या इति उपासना। सम्यक् भवति। आसीनाधिकरणम् इति अग्रिमम् अधिकरणं भवतु। कर्मसम्बद्धेषु तावत् उपासनेषु कर्मतन्त्रत्वात् न आसीनादिचिन्ता, नापि सम्यक् दर्शने वस्तुतन्त्रत्वात् ज्ञानस्य। इतरेषु उपासनेषु किम् अनियमेन तिष्ठन् आसीनश्चयानो वा प्रवर्तेत उत नियमेन आसीन एव इति चिन्तयति भवतु। सद्यः उपासनाविषयः एव विचारः चलति खलु। इदानीं स्वतन्त्रोपासनानां ग्रहणं सद्यः, नाम स्वतन्त्रोपासनानि इत्युक्तौ एतावत्पर्यन्तम् आदित्योद्गीतः इत्यादिषु, नाम एतावत्पर्यन्तं गताधिकरणे यच्चिन्तितम् अङ्गावबद्धोपासनं यच्चिन्तितं तत्
तत्र अङ्गावबद्धोपासनेषु नियमादिकं कथम् आगच्छति नाम उपासनं उपविशन् यजमानः नाम यः करोति उपासनं सः उपविशन् तेन उपविशन् उपासनं कर्तव्यं वा अथवा तिष्ठन् कर्तव्यं वा इत्यादि नियमाः अङ्गावबद्धोपासनेषु नागच्छति। कुतः? कर्म यथा भवति। इदानीम् उद्गानवेलायाम् उद्गीतं यदा वदति तदा उद्गीते आदित्यदृष्टिः कर्तव्या खलु। उद्गानवेलायां सः यथा तिष्ठति नाम सः उपविश्य उद्गीतं वदति चेत् उपविशन्नेव उद्गीते आदित्यदृष्टिं करोति। यदि तिष्ठन् उद्गीतं वदति तर्हि तिष्ठन्नेव उद्गीते आदित्यदृष्टिं करोति। अतः अङ्गावबद्धोपासनेषु तिष्ठन् वा उपविशन् वा इति विचारो नास्ति। कथं करोति, तिष्ठन् उपासनं करोति वा उपविशन् उपासनं करोति वा इत्यत्र विचारः नास्ति अङ्गावबद्धोपासनेषु। किन्तु स्वतन्त्रोपासनानि भवन्ति खलु। यथा आदित्यो ब्रह्मेत्यादेशः इति वर्तते। आदित्य उपासना, आदित्यो ब्रह्मा इति उपासना। आदित्यो ब्रह्मा इति उपासनवेलायां स्वतः स्वयं करोति। तत्र अङ्गीभूतं कर्म किमपि नास्ति। अतः सः उपविशन् करोति वा तिष्ठन् करोति वा कथं कर्तव्यम् इति जिज्ञासा भवत्येव। ओङ्कारादि उपासनास्थले अपि एवमेव गतिः। अतः तत्र चिन्त्यते इतरेषु तत्रैव पश्यतु कर्मसम्बद्धेषु तावत् उपासनेषु कर्मतन्त्रत्वात् न आसीनादिचिन्ता। तत्र आसीनादिचिन्ता न भवति। नापि सम्यक् दर्शने वस्तुतन्त्रत्वात् ज्ञानस्य। सम्यक् दर्शनस्य इदानीं सम्यक् दर्शनं नाम ब्रह्मज्ञानार्थं सः उपविशन् ब्रह्मविचारं करोति वा तिष्ठन् करोति वा इत्यत्र नियमः कोऽपि नास्ति। यतः वस्तुतन्त्रं ब्रह्मज्ञानं वस्तुतन्त्रं न तु शरीरक्रियादितन्त्रम्। अतः अस्ति खलु तत्र आसुप्तेरामृतेः कालम् इत्यत्र मन्त्रस्य आदौ किञ्चित् वर्तते। गच्छतस्तिष्ठतो वापि जाग्रतस्वपतोऽपि वा न विचारपरञ्चेतो यत्रासो मृत उच्यते आसुप्तेरामृतेः कालं न येद् वेदान्तचिन्तया इति उपनिषद्वाक्यं। तत्र गच्छतः तिष्ठतः जाग्रतः स्वपतः नाम समयः कोऽपि भवतु अवस्था कापि भवतु ब्रह्मविचारस्तु कर्तव्य एव इति। यतः वस्तुतन्त्रत्वात् तत्र वस्तुतन्त्रत्वात् आसीनादि विचारः कोऽपि नास्ति ब्रह्मज्ञानस्य वस्तुतन्त्रत्वात्। इतरेषु तु उपासनेषु किम् अनियमेन तिष्ठेरन् अनियमेन तिष्ठन् आसीनः शयानो वा प्रवर्तेत उत नियमेन आसीन एव इति चिन्तयति। अवगतम्? इदानीम् अनियमः वर्तते वा तत्र तिष्ठन् वा उपासनं करोति, आसीनो वा उपासनं करोति, शयानो वा उपासनं करोति इति अनियमः वर्तते वा नियमः कश्चन वर्तते वा इति तत्र जिज्ञासा। तत्र मानसत्वाद् उपासनस्य अनियमः शरीरस्थितेः इत्येवं प्राप्ते ब्रवीति। पूर्वपक्षः अवगतः खलु। उपासनं नाम मानसी क्रिया, मानसक्रियाविशेषः मानसी क्रियारूपा उपासना। अतः तत्र मनः प्रधानं, शरीरक्रिया तु तत्र प्राधान्यं न वहति। अतः अनियमेन कर्तुं शक्नोति इति तत्र पूर्वपक्षे प्राप्ते एवं सिद्धान्तः उच्यते। आसीन एव आसीनः सम्भवात् इति सूत्रम्। आसीन एव उपासनं करोति कुर्यात्। कुतः? सम्भवात् इति तदेव वदन्ति। कुतः सम्भवात्? उपासनं नाम समानप्रत्यय प्रवाहकरणं। तदेव खलु उपासनं नाम समानप्रत्ययधारा। अत्र तैलधारावत् इति वदन्ति। यथा तैलधारा नैरन्तर्येण चलति तद्वत् प्रत्ययधारा नैरन्तर्येण भवति चेत् उपासना इति तस्य नाम आगच्छति। एवञ्च समानप्रत्ययप्रवाहकरणं न च तत् गच्छतः धावतो वा सम्भवति गत्यादीनां चित्तविक्षेपकरत्वात्। सम्यक्। इदानीं सः गच्छति, गमनवेलायां
यदि मनः अन्यत्र भवति तर्हि किं भवति? आक्सिडेंट भवति। केचन कुर्वन्ति खलु, हस्ते मोबैल् स्थापयित्वा तं मोबैल् एव ध्यायमानः गच्छति रोड् मध्ये, किं भवति? आक्सिडेंट भवति। अतः गमनवेलायां मार्गः कथं वर्तते इति द्रष्टव्यं भवति। एवं यदा धावति तदा अपि एवमेव। एवं तत्र सर्वत्रापि चित्तविक्षेपः अवश्यं भावि। अतः एकाग्रतया एकप्रत्ययप्रवाहः कर्तुं न शक्यते। समानप्रत्यय सन्तानः तत्र नैव सम्भवति गमनवेलायां धावनवेलायां वा गत्यादीनां चित्तविक्षेपकरत्वात्। तिष्ठतोपि देहधारणे व्यापृतं मनः न सूक्ष्मवस्तुनिरीक्षणक्षमं भवति। कदाचित् पाठादिकं यदा चिन्तयति तदा एकत्र तिष्ठन् तथा पाठादीनां चिन्तनं कर्तुं शक्यते, किन्तु ध्यानं नाम सूक्ष्मवस्तुनः ध्यानं यदि कर्तव्यं तर्हि तिष्ठन् चेत् देहधारणे व्यापृतं मनः वर्तते इति कृत्वा मनः अस्मिन् विषये एकाग्रतया न तिष्ठति। यतः कदाचित् देहः पतेत्, अतः मनः देहधारणे व्यापृतं भवति, एकाग्रतया उपासनायां न प्रवर्तते। अतः तिष्ठतोपि देहधारणे व्यापृतं मनः न सूक्ष्मवस्तुनिरीक्षणक्षमं भवति। शयानस्यापि अकस्मादेव निद्रया अभिभूयेत। शयानस्य तु वक्तुं नैव शक्यते। इदानीं केचन तथा शयानस्सन्तः पठन्ति, शयानस्सन् कश्चन पठति, पठित्वा पठित्वा किं भवति? मुखस्य उपरि पुस्तकम् आगच्छति, सः निद्रायां गच्छति, एवमेव गच्छति। अतः यदि पुस्तकादिपठने एवं स्थितिः तर्हि सूक्ष्मवस्तुध्यानविषये का स्थितिः स्यात्? अवश्यं निद्रा आगच्छति। अतः उपविश्य उपासनं करोति चेदेव तत्र सम्यक् सम्भवति। शयानस्यापि अकस्मादेव निद्रया अभिभूयेत। आसीनस्य तु एवं जातीयकः भूयान् दोषः सुपरिहरः इति सम्भवति तस्य उपासनम् खलु। यदि उपविशन् करोति तर्हि निद्रा नागच्छति वा इत्युक्तौ कदाचित् आगच्छति, किन्तु सुपरिहरः, निद्रा परिहर्तुं शक्यते, चित्तविक्षेपोऽपि अवश्यं परिहर्तुं शक्यते। अतः सुपरिहरः इति कृत्वा आसीनः एव कुर्यात् इति तत्र निर्णयः कृतः। प्रथमं सूत्रं, तदनन्तरं द्वितीयं सूत्रम्। अपि च ध्यानाच्च कारणात् आसीनः एव करोति। अपि च ध्यायत्यर्थः एषः यत् समानप्रत्ययप्रवाहकरणम्। उपासनं नाम ध्यानसमानार्थकः भवति। उपासनं नाम ध्यानसमानार्थकं। ध्यानसमानार्थकत्वे ध्यानं कथं क्रियते तद्वदेव इदमपि कर्तव्यं। नाम अन्यत्र ध्यानं कथं प्रसिद्धं तद्वदेव उपासना अपि कर्तव्या भवति। ध्यायतिश्च प्रशिथिल अङ्गचेष्टेषु प्रतिष्ठितदृष्टिषु एकविषयाक्षिप्तचित्तेषु उपचर्यमाणो दृश्यते। तत्र ध्यानशब्द उपचारः कुत्र भवति इति प्रथमं पश्यतु। ध्यायति बकः, ध्यायति प्रोषितबन्धुः। इदानीं पश्यतु, ध्यायति बकः। इदानीं बकः तत्र सरसि स्थित्वा किं करोति? ध्यायति नाम एकाग्रतया तमेव प्रदेशं पश्यति, अथवा मीनविशेषं तथैव पश्यति कदा ग्रहणं कर्तव्यमिति। नाम एकाग्रतया एकत्र स्थित्वा यदा करोति तदा खलु। इदानीं तत् पश्यतु। प्रशिथिल अङ्गचेष्टेषु प्रतिष्ठितदृष्टिषु एकविषयाक्षिप्तचित्तेषु। अवगतं खलु? अङ्गचेष्टाः प्रशिथिलाः भवेयुः, नाम अङ्गचेष्टा न भवेत्। एवं दृष्टिः एकत्र केन्द्रीकृतः प्रतिष्ठितः स्यात्, प्रतिष्ठिता स्यात् दृष्टिः। एकविषयाक्षिप्तचित्तेषु, चित्तमपि एकविषये आक्षिप्तं प्रतिष्ठितं स्यात्। इदं सर्वं कदा सम्भवति इति अस्माभिः चिन्तितं। गच्छतः धावतो वा अथवा शयानो वा एवं इदं कर्तुं न शक्नोति। कदाचित् स्थित्वा कर्तुं शक्नोति, किन्तु तत्रापि देहधारणे व्यापृतं मनः भवति इति उक्तं।
अतः आसीनस्यैव ध्यायत्यर्थः सम्भवति इति कृत्वा ध्यानाच्च हेतोः आसीनः एव कुर्यात्। ध्यायति प्रोषितबन्धुः इत्युक्तौ या चिन्तितं खलु प्रोषितः अन्यत्र गतः बन्धुः कश्चन सः कथमस्ति इदानीं पुत्रः पठनार्थम् अन्यत्र गतश्चेत् पिता किं करोति सः कथं तस्य भोजनव्यवस्थादिकं सम्यक् अस्ति वा इति तत्रैव तमेव चिन्तयन् यथा भवति चिन्तयन् नास्ति तस्य ध्यानत्वव्यवहारः यथा तद्वत् एकाग्रतया चिन्तनायां सत्यामेव ध्यानशब्दार्थः सम्भवति उपासनाशब्दार्थः। अतः आसीनः एव करोति तस्मादपि आसीनकर्म उपासनम् अचलत्वं च अपेक्ष्य। अवगम्यते खलु? कुत्रापि सन्देहः भवति चेत् पृच्छतु, चिन्ता नास्ति। अचलत्वं च अपेक्ष्य अपि च ध्यायतीव पृथिवी इत्यत्र पृथिव्यादिषु अचलत्वम् अपेक्ष्य ध्यायति वादः भवति। तच्च लिङ्गम् उपासनस्य आसीनकर्मत्वे। अचलत्वं च अपेक्ष्य नाम यत्र यत्र उपासना विधीयते तत्र अचलत्वं कथञ्चित् उपदिशति श्रुतिः। पश्यतु, ध्यायतीव पृथिवी पृथिवी ध्यायतीव तिष्ठति इति नाम तत्र किं भवति? पृथिवी न चलति इति नाम न चलति इत्युक्तौ एतादृश ज्योतिषरीत्या नास्ति। इदानीम् अत्र पृथिवीविशेषः पाषाणविशेषः, अयं पाषाणविशेषः न चलति खलु, स्थिरः वर्तते। एवञ्च एतादृश अचलत्वम् अपेक्ष्य यथा ध्यायति इति प्रयोगः कृतः तद्वशात् अस्माभिः ज्ञातव्यं भवति अचलत्वम् आसीनस्यैव सम्भवति सम्यक्। अतः आसीनः एव ध्यानं कुर्यात्, उपासनं कुर्यात्। एवञ्च अचलत्वं चापेक्ष्य स्मरन्ति च इति। स्मरन्त्यपि च शिष्टाः उपासनाङ्गत्वेन आसनं। शिष्टाः उपासनाङ्गत्वेन आसनं स्मरन्ति नाम स्मृतौ क्वचित् विधिर्वर्तते। नाम उपनिषत्सु कदाचित् आसनादिविधिः न श्रूयते कदाचित्, तथापि क्वचित् श्रूयते। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः इति भगवद्गीतायां स्मृतौ तत्र ध्यानाङ्गत्वेन आसनं विहितं। तत्र अस्ति खलु, नात्युच्छ्रितं नातिनीचं चैलाजिन कुशोत्तरम् इति कुत्र उपविश्य उपासनं कर्तव्यम् इति देशविशेषः आसनविशेषः सर्वमपि तत्र उक्तः। एवं पातञ्जलयोगसूत्रेष्वपि पद्मासनादिविशेषाः अपि उक्ताः। अतः तत्र आसीनः सन्नेव उपासनं कर्तव्यम् इति ज्ञायते। अत एव पद्मकादीनाम् आसनविशेषाणाम् उपदेशः योगशास्त्रे। योगशास्त्रेऽपि पद्मकादीनाम् आसनानाम् उपदेशः अत एव कृतः यतः उपासनम् उपविशन्नेव कुर्यात् इति। भवतु। अनेन इदं समाप्तं, इदम् अधिकरणं समाप्तम्। अग्रे गच्छामः। अत्र अस्मिन् अधिकरणे क्लेशः कोऽपि नास्ति खलु, तथा विचारः कोऽपि नास्ति, सर्वम् अवगतं। सम्यक्। पुनः अत्रैव अन्यः विचारः, देशविशेषनियमः वर्तते वा इति। यथा आसनादिविचारः यथा कृतः तथा प्रदेशविशेषविषये इदानीं विचारः क्रियते। नाम कीदृशे प्रदेशे उपासनं कर्तव्यं, तत्र नियमः कोऽपि वर्तते वा इत्युक्तौ तत्र वदन्ति, यत्र एकाग्रता तत्र विशेषात्। यत्र एकाग्रता सम्भवति तादृशे प्रदेशे उपासना कर्तव्या। अत्र आसनवत् नियमः कोऽपि नास्ति। नाम अत्रैव कर्तव्यमिति नियमः कोऽपि नास्ति। अत्र क्रियते चेत् सम्यक् भवति, उपासना सम्यक् शक्यते इति भगवद्गीतायां वा योगशास्त्रे वा क्वचित् उपदेशाः सन्ति। नाम तादृशप्रदेशेषु मनसः आनुकूल्यं भवति इति क्वचित् उपदिष्टं, तावदेव। किन्तु नियमः कोऽपि नास्ति। गृहे न कर्तव्यं,
बहिः न कर्तव्यं तत्र अरण्ये एव कर्तव्यम् इति कोऽपि नियमो नास्ति प्रदेशविशेषस्य नियमः कोऽपि नास्ति आसीनः आसीनः सन् कुर्यात् इत्येव तदेव इदानीं चिन्तयति दिग्देशकालेषु संशयः नाम कस्यां दिशि नाम इदानीं पूर्वाभिमुखः सन् कुर्याद् वा पश्चिमाभिमुखः सन् कुर्याद् वा पूजाविशेषे वर्तते खलु पूर्वाभिमुखः सन् कुर्यादिति अथवा पितृकर्म क्रियते चेत् दक्षिणाभिमुखः सन् कुर्यादिति तद्वदत्र देशविशेषनियमः दिग्विशेषनियमः वर्तते वा एवं देशविशेषनियमः एतादृशप्रदेशेषु नाम इदानीं सन्ध्यावन्दनादिकं कुत्र कर्तव्यम् इत्युक्तौ यदि शक्यते तर्हि नदीतीरे कर्तव्यम् अथवा मन्दिरे अथवा तत्र कुत्रापि न सम्भवति चेत् अन्तिमे गृहेपि कर्तुं शक्यते इति तत्र स्तराः उक्ताः एवं यागविशेषस्थलेपि एतादृशप्रदेशेषु यागः कर्तव्यः इति देशविशेषः तत्र नियम्यते यथा क्वचित् चतुष्पथहोमः इति भवति चतुष्पथे जुहोति इति तत्र जंक्षन् भवति खलु चतुष्पथं यत्र भवति तत्र चतुष्पथे होमः कर्तव्यः अत्र देशनियमः वर्तते अयं होमः चतुष्पथे एव कर्तव्यः अयं होमः तथा नियमः कोऽपि वर्तते वा किञ्च कालनियमः इदानीं प्रातरग्निहोत्रं सायमग्निहोत्रं प्रातःसन्ध्यावन्दनं माध्याह्निकसन्ध्यावन्दनं इति यथा कालनियमः वर्तते तथा कालनियमः कोऽपि वर्तते वा इति तत्र संशयः किमस्ति कश्चिन् नियमः नास्ति वा अत्र नियमः किम् अस्ति वा नास्ति वा प्रायेण वैदिकेषु आरम्भेषु दिगादिनियमदर्शनात् स्यात् इहापि कश्चिन् नियमः इति यस्य मतिः तं प्रत्याह भवति खलु वैदिकेषु दिग्देशकालादिनियमः प्रायशः दृश्यते सर्वत्र प्रायशः नास्ति सर्वत्र नियमाः सन्ति अतः वैदिकत्वाविशेषात् तत्रापि नियमः स्यादेव इति यस्य मतिः तं प्रति आह दिग्देशकालेषु अर्थलक्षणः एव नियमः नाम आर्थिकः नियमः यत्रैव अस्य दिशि देशे काले वा मनसः सौकर्येण एकाग्रता भवति तत्रैव उपासीत प्राचीदिक पूर्वाह्न प्राचीनप्रवणादिवत् विशेष अश्रवणात् एकाग्रतायाः इष्टायाः सर्वत्र अविशेषात् इदमवगतं खलु यत्रैव अस्य दिशि देशे काले वा मनसः सौकर्येण एकाग्रता भवति तत्रैव उपासीत इति स्पष्टम् उक्तम् कुतः इत्युक्तौ नियमकारणस्य शास्त्रस्य अभावात् तत्र प्राचीनप्रवणे जुहोति इति वर्तते क्वचित् प्राचीनप्रवणं नाम एतादृश स्लोप् प्राग्दिशमुद्दिश्य भवेत् नाम एवं पश्चिमायां दिशि एवं उन्नतिः भवेत् एवं प्राचीन दिशिमुद्दिश्य प्रावण्यं भवेत् तथा तत्र तादृशे प्रदेशे क्वचित् कश्चन किञ्चित् कार्यं विहितं तद्वत् अत्र नियमः कोऽपि न श्रूयते प्राचीनप्रवणे इति वत् अत्र नास्ति एवञ्च प्राचीदिकी इति वा पूर्वाह्नम् अपराह्नम् इति वा कोऽपि निर्बन्धः अत्र न श्रूयते अतः किञ्च एकाग्रतायाः इष्टायाः सर्वत्र अविशेषात् अत्र अभिप्रेता नाम उपासनायाम् अत्यन्तम् इष्टा अभिप्रेता का वर्तते इत्युक्तौ एकाग्रता सा एकाग्रता अस्मिन्नेव काले भवति अस्मिन्नेव देशे भवति अस्यामेव दिशि भवति इति नास्ति खलु नियमः कर्तुं न शक्यते सर्वत्र अविशेषात् ननु विशेषमपि केचित् आमनन्ति केचित् विशेषम् आमनन्ति तर्हि नियमो नास्ति इति वदन्ति कथं समे शुचौ देशे शर्करा वह्नि वालुका विवर्जिते शब्दजलाश्रयादिभिः मनोनुकूले न तु चक्षुपीडने गुहानिवाताश्रयणे प्रयोजयेत् इति श्वेताश्वतरोपनिषदि वर्तते उपनिषद्देव साक्षात् श्रूयते किं समे शुचौ देशे
समः देशः स्यात्, शुद्धः देशः स्यात्। शर्करा वह्नि वालुका विवर्जिते, शर्करा नाम धूलिः इति तथा स्वीकरोतु। वह्नि वह्नि वालुका विवर्जिते, एवं शब्दजलाश्रयादिभिः विवर्जिते। शब्दं करोति नाम अतीव शब्दकरप्रदेशः कश्चन वर्तते, एवं जलाशयोपि अतीव शब्दं करोति। तादृशजलाशयप्रदेशे चेत् एकाग्रता न भवति, जलाशयस्य उपरि मनः गच्छति। अस्माभिः चिन्त्यते नाम सिटीतः जलाशयं गत्वा सम्यक् सौण्ड् आगच्छति, अत्र स्थित्वा ध्यानं कर्तुं शक्यते इति। तत्र स्थित्वा ध्यानं करोति चेत् शब्दध्यानं भवति, न तु आदित्यादि ध्यानं, ब्रह्मध्यानं वा न सम्भवति। शब्दे मनः गच्छति। अतः अतीव शब्दं करोति यः जलाशयः, तस्य समीपे न कर्तव्यं, तद्विवर्जिते। मनोनुकूले न तु चक्षुपीडने, चक्षुपीडा अपि न स्यात्। अतीव आतपः वर्तते चेत् चक्षुपीडा अपि भवति खलु। साक्षात् यदि सूर्यः मुखे पतति चक्षुपीडा भवति। एवं गुहानिवाताश्रयणे प्रयोजयेत्, गुहायां भवेत्, यतः रक्षणं भवति, किञ्च तत्र निवातोऽपि भवेत्, वातानुकूलता भवेत्, अन्यथा सफिकेशन् भवति खलु। अतः वातानुकूलता स्यात्, गुहाप्रदेशः स्यादिति श्वेताश्वतरोपनिषदि वर्तते। एवं श्रूयते खलु, तर्हि अनियमः इति कथं वदन्ति इति चेत् उच्यते। सत्यमस्ति एवं जाति एकः नियमः, सतित्वे तस्मिन् तद्गतेषु विशेषेषु अनियमः इति सुहृद्भूत्वा आचार्यः आचष्टे। नाम आचार्यः अत्र एवं वदति, उपनिषत्सु नियमः दृश्यते, तथापि नियमाः सन्ति चेदपि यत्र मनसः आनुकूल्यम् आगच्छति तत्रैव करोतु इति सुहृद्भूत्वा आचार्यः वदति। नाम श्रूयमाणं नियममपि किञ्चित् उल्लङ्घ्य इव आचार्यः वदति इति प्राथम्येन उक्तं। किन्तु तदनन्तरं पश्यतु, मनोनुकूले इति च एषा श्रुतिः यत्र एकाग्रता तत्रैव इत्येतदेव दर्शयति। वस्तुतः एतद् उल्लङ्घ्य न वदति आचार्यः। आचार्यो नाम अत्र बादरायणः। अयम् आचार्यः श्रुतिम् उल्लङ्घ्य न वदति, तत्र मनोनुकूले इति वर्तते खलु, एतादृशस्थले मनोनुकूलता भवति, अतः तादृशप्रदेशे स्यादिति मनोनुकूलतोद्देशेनैव नियमाः उक्ताः। अभिप्रेतं तु तत्र मनसः आनुकूल्यमेव, न तु प्रदेशविशेषनियमः इति स्पष्टम् अवगम्यते खलु। एवञ्च अत्र अन्ततो गत्वा किमस्ति, यत्र एकाग्रता तत्रैव उपासना अविशेषात्। अविशेषात् नाम विशेष अश्रवणात् इति भवति। यतः अत्र विशेषश्रवणमपि मनोनुकूलोद्देशेनैव वर्तते। मनसः आनुकूल्यता एतादृशप्रदेशेषु भवति इति नियमाः क्वचित् दृश्यन्ते, उपासनाङ्गत्वेन नियमाः न सन्ति। उपासना मनसः आनुकूल्यं भवति चेत् कुत्रापि उपासना कर्तुं शक्यते। सम्यक् भवतु। इतोपि समयः वर्तते खलु, अग्रेपि किञ्चित् पठामः। सम्भवति इति मन्ये। एकवादनपर्यन्तं इदमपि अल्पमेव अस्ति, अधिकरणं चिन्ता नास्ति। आप्रायणात् तत्रापि दृष्टम् इति एतत् सम्बद्धमेव वर्तते। आप्रायणात् तत्रापि दृष्टम्। आवृत्तिः सर्वोपासनेषु आदर्तव्या इति स्थितम् आद्ये अधिकरणे। आद्ये अधिकरणे तत्र उक्तं खलु, आवृत्तिरसकृदुपदेशात् इति। असकृदुपदेशात् आवृत्तिः कर्तव्या उपासनानाम् इति। ब्रह्मोपासनानां तु अस्ति एव दृष्टफलत्वात्, इतर उपासनानामपि आवृत्तिः अर्थात् तत्र लभ्यते एव। यतः अन्तर्नीत आवृत्तिगुणकमेव उपासनम् अत्र
विदधाति श्रुतिः इति उक्तं खलु। अन्तर्नीतावृत्तिगुणः अत्र वर्तते खलु। अतः तत्र स्थितम् आद्ये अधिकरणे सर्वेषु उपासनेषु आवृत्तिः आदर्तव्या इति। तत्र यानि तावत् सम्यक् दर्शनार्थान् उपासनानि तानि अवघातादिवत् कार्यपर्यवसानानि इति ज्ञातमेव येषाम् आवृत्तिपरिमाणं भवति। इदानीं सम्यक् ज्ञानोद्देशेन उपासनानि यानि विहितानि यानि क्रियमाणानि दृश्यन्ते तेषाम् उपासनानां नाम इदानीं निदिध्यासनं वर्तते। वेदान्तविषयस्य जीवब्रह्मैक्यविषयकनिदिध्यासनं क्रियते। कियत् कालं कर्तव्यं निदिध्यासनम् इत्युक्तौ फलोत्पत्तिपर्यन्तं ब्रह्मज्ञानोत्पत्तिपर्यन्तम् इति तत्र परिमितिः ज्ञायते। कियत् कालम् आवृत्तिः कर्तव्या इति। न हि सम्यक् दर्शने कार्ये निष्पन्ने यत्नान्तरं किञ्चित् शासितुं शक्यम् अनियोज्य ब्रह्मात्मत्व प्रतिपत्तेः शास्त्रस्य अविषयत्वात्। तत्रैव अस्माभिः चिन्तितं खलु सम्यक् दर्शने कार्ये निष्पन्ने कार्यं नाम फलं सम्यक् दर्शनरूपे फले उत्पन्ने सति तत्र यत्नान्तरं किञ्चित् शासितुं न शक्यते। ब्रह्मज्ञानिनं प्रति यत्नान्तरं किञ्चित् विधातुं न शक्यते। कुतः अनियोज्य ब्रह्मात्मत्व प्रतिपत्तेः अहं ब्रह्मास्मि इति सः जानाति। ब्रह्म कीदृशमस्ति अनियोज्यं नियोग अविषयभूतं ब्रह्म वर्तते। अतः शास्त्रस्य अविषयत्वात् नाम तं प्रति शास्त्रं नैव प्रवर्तते। इदानीं कश्चन काष्ठविशेषः वृक्षः वर्तते। वृक्षं प्रति श्रुतिः आगत्य किमपि विदधाति वा ज्योतिष्टोमेन स्वर्गकामो ये जेता इति न विदधाति। कुतो न विदधाति नियोग अविषयत्वात् नियोज्यत्वं नास्ति। एवमेव यः ब्रह्मात्मा संजातः ब्रह्मज्ञानी सः अनियोज्यो भवति। अतः शास्त्राविषयः सः तं प्रति विधानान्तरं किमपि न भवति। एवञ्च ब्रह्मज्ञानोत्पत्तिपर्यन्तमेव ब्रह्मविषयक निदिध्यासनादि उपासना इति तत्र परिमितिः ज्ञायते सम्यक्। किन्तु प्रकृते अत्र पश्यतु यदि पुनः अभ्युदयफलानि तेष्वेषा चिन्ता किं कियन्तं किञ्चित् कालं प्रत्ययम् आवृत्य उपरमेत् उत यावज्जीवम् आवर्तयेत् इति। तत्र अभ्युदयार्थं नाम ब्रह्मलोकप्राप्त्यर्थम् अथवा लोकान्तरप्राप्त्यर्थं कथञ्चित् उपासनादि बहूनि उपासनानि श्रूयन्ते खलु। उपनिषत्सु एव श्रूयन्ते उपासनानि। एवञ्च अभ्युदयार्थानि उपासनानि यानि सन्ति तेषां का परिमितिः कियत् कालम् आवृत्तिः कर्तव्या किञ्चित् कालम् आवृत्य स्थापनीयं वा अथवा यावज्जीवम् आवृत्तिः कर्तव्या वा इति तत्र विचारे सति किं तावत् प्राप्तम् कियन्तञ्चित् कालं प्रत्ययम् अभ्यस्य उत्सृजेत्। कुतः आवृत्तिविशिष्टस्य उपासनशब्दार्थस्य कृतत्वात् इत्येवं प्राप्ते ब्रूमः। तदेव उक्तं खलु अन्तर्नीत आवृत्तिगुणकम् उपासनं विधीयते इति। अन्तर्नीत आवृत्तिगुणक उपासना शब्दस्य परिसमाप्तिः किञ्चित् काल आवृत्त्यापि सम्भवति खलु। तेन शास्त्रार्थः कृतो भवति। आवृत्तिः किञ्चित् कालं क्रियते चेदपि युज्यते। अतः किञ्चित् कालमेव आवृत्तिः युक्ता शास्त्रार्थस्य कृतत्वात् इत्येवं प्राप्ते ब्रूमः। आप्रायणात् तत्रापि दृष्टम् इति। आप्रायणात् आङ्मर्यादाभिविध्योः इति वर्तते खलु। प्रायणं नाम मरणम् आप्रायणं नाम मरणपर्यन्तम् इत्यर्थः। तदेव आप्रायणादेव आवर्तयेत् प्रत्ययम् प्रत्ययावृत्तिः मरणकालपर्यन्तं कर्तव्या एव प्रत्ययावृत्तिः। अन्त्यप्रत्ययवशात् अन्त्यप्रत्ययवशात् अदृष्टफलप्राप्तेः
भवतु। इदानीं किं भवति, इदम् अग्रे स्पष्टी भविष्यति। इदानीम् उपासनं क्रियते खलु। उपासनायां मरणकाले अन्ते यद् ज्ञानं भवति तद् ज्ञानं नाम सः सः प्रत्ययविषय अन्तिमः आवृत्तप्रत्ययविशेषः, एतावत्पर्यन्तं प्रत्ययावृत्तिः कृता, अन्तिमः यः प्रत्ययविशेषः वर्तते स एव लोकान्तरप्राप्तिरूपम् अदृष्टं फलं दास्यति इति। तत्र वदति कर्माण्यपि हि जन्मान्तरोपभोग्यं फलं आरभमाणानि तदनुरूपं भावना विज्ञानं प्रायणकाले आक्षिपन्ति। सविज्ञानो भवति, सविज्ञानमेव अन्वाक्रमति। यच्चित्तस्थैनेष प्राणमायाति, प्राणस्तेजसा युक्तः सः आत्मना यथा संकल्पितं लोकं नयति इति चैवम् आदिश्रुतिभ्यः। तत्र इदं ज्ञातं खलु। अत्र भगवद्गीतायां ध्यानयोगे आगच्छति। यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भाव भावितः इति। सदा तद् अग्रे तदपि आगच्छति। अत्र उदाहरणत्वेन भवतु। सदा तद्भाव भावितः सन् नाम तमेव भावं सदा भावेन् तद्भाव भावितः सन् यदा भवति तदा अन्तिमे क्षणे तमेव भावं स्मरति, स्मृत्वा च तमेव भावं प्राप्नोति इति तत्र अर्थः भवतु। अत्र विवक्षितं किम् इति किञ्चित् चिन्तयामः। इदानीं मरणकाले किं भवति, अस्माकं निकटे सञ्चितकर्माणि बहूनि भवन्ति खलु। बहूनि सञ्चितकर्माणि भवन्ति। तत्र एकं कर्म मनुष्यजन्म फलकं वर्तते, अपरन्तु स्वर्गलोकप्रापकं कर्म वर्तते, अपरन्तु शुनकादि जन्म प्रापकं वर्तते इति बहुविध सञ्चितकर्माणि तत्र अस्माकं निकटे भवन्ति। तेषां सर्वेषामपि मरणकाले उद्भवः भवति। यत् तावत् पर्यन्तं जडवद् भवति तत्सर्वं कर्म, तदा किञ्चित् तस्य चेतनत्वम् आगतम् इव भवति। परस्परं तेषां कोलाहलः भवति। नाम किञ्चित् उदाहरणार्थं वदामि। तत्र सर्वेषां सञ्चितकर्माणां कोलाहलः इव भवति। तत्र बलप्रदर्शनं कस्य सञ्चितकर्मणः प्राबल्यं भवति तदेव सञ्चितकर्म फलमुखं सत् प्रारब्धकर्म इति भवति। अवगतं? नाम मरणकाले बहूनि सञ्चितकर्माणि भवन्ति, तेषु यत् बलवत् भवति, बलवत्तमं यत् कर्म भवति, यत् सञ्चितकर्म तदेव फलं जनयिष्यति। भवतु इदानीं सञ्चितकर्मसु बलवत्वं कथं निर्धार्यते इत्युक्तौ अन्तिमक्षणे यस्य भावविशेषस्य, यस्य जन्मविशेषस्य स्मरणं भवति, तज्जन्म फलकस्य कर्मविशेषस्य प्राबल्यम् आगच्छति। तत्कर्म इतराणि कर्माणि पराजित्य तदेव फलमुखं सत् प्रारब्धकर्म भवति, फलं दास्यति इति तत्र विचारः। अयं विचारः सूत्रभाष्ये एव क्वचित् आगतः। अधिकरणं स्मरामि। क्वचित् अधिकरणे आगतं तृतीयाध्यायस्य तृतीयपादे इति चिन्तयामि। तृतीयपादे नास्ति, द्वितीयपादे, तृतीयाध्यायस्य द्वितीयपादे प्रथमम् अधिकरणं भवतु। अधिकरणम् इदानीं न स्मरामि। तत्र अयं विचारः क्वचित् आगतः। प्रथमाधिकरणे वा द्वितीयाधिकरणे वा वर्तते। भवतु। इदानीम् एतावत्पर्यन्तम् अस्ति खलु। अन्ततो गत्वा किमस्ति, प्रायणकाले यस्य भावविशेषस्य, यस्य जन्मविशेषस्य स्मरणं भवति तादृश जन्मदायकं कर्म प्रबलं सत् फलमुखं भवति इति अस्माभिः चिन्तितम्। अतः कर्माण्यपि इदानीं ज्योतिष्ठोमादिकर्माणि भवन्ति खलु। इदानीं ज्योतिष्ठोमेन स्वर्गकामो यजेत इति विधिमनुसृत्य कश्चन ज्योतिष्ठोमयागं कृतवान्, तेन अपूर्वं सञ्जातम्। इदञ्च अपूर्वं किं करोति इत्युक्तौ अन्तिमे काले, अन्तिमे क्षणे आगामिजन्मनः ज्ञानं स्मरणम् उत्पादयिष्यति। नाम किञ्चित् स्फुरणम् इत्युच्यते।
आगामि जन्म विषयकं स्फुरणं किञ्चित् उत्पादयिष्यति एवञ्च स्वर्गविषयकस्फुरणं तस्य भवति एवञ्च तृणजलूकावत् जलूका नाम कीटविशेषः एकं तृणं यदा नाम एकस्मात् तृणात् तृणान्तरं गच्छति सा जलूका तृणान्तरं गृह्णन्नेव पूर्वं तृणं जहाति सः एवमेव जीवोऽपि उत्तरं शरीरं भाविशरीरं भावनाविशेषरूपेण गृह्यमाणः एव पूर्वं इदं शरीरं त्यजति इति तत्र विचारः इति चिन्ता वर्तते सम्यक् एवञ्च तदर्थं कर्म किं करोति ज्योतिष्ठोमादि यागोऽपि तत्र स्फुरणविशेषं जनयिष्यति तादृशस्फुरणम् आधारीकृत्य अग्रिमे सः स्वर्गं गच्छति इति विचारः कर्मविषये एवं चेत् तर्हि उपासनाविषयेपि एवमेव वक्तव्यं खलु उपासनायामपि आजन्म यः यमेव भावं भावयन् भवति सदा तद्भावभावितः सन् भवति अन्तिमे काले तमेव विषयं तदेव जन्म आलोचयति तस्य स्फुरणे आगच्छति तदा किं भवति सः प्रत्ययः अन्तिमे आगतः सः प्रत्ययः तं लोकं प्रापयति इति अवगतम् एवञ्च अन्तिमे काले तस्य स्फुरणं भवेत् चेत् आजन्म तेन प्रत्ययावृत्तिः कर्तव्या एव भवति इति अत्र निर्धारितं तदेव अत्र पश्यतु कर्माण्यपि हि जन्मान्तरोपभोग्यं फलम् आरभमाणानि तदनुरूपं भावनाविज्ञानं प्रायणकाले आक्षिपन्ति भावनाविज्ञानं प्रायणकाले आक्षिपन्ति कर्माणि भावि जन्मानुरूपं तत्र वेदवाक्यमेव वर्तते उपनिषद्वाक्यं सविज्ञानो भवति सविज्ञानमेव अन्ववक्रामति गच्छति इतः कथं गच्छति सविज्ञानः भावनाविज्ञानसहितः भाविकर्म किं भवति इति अन्तिमे क्षणे ज्ञात्वैव सः इतः उत्क्रान्तो भवति इति यच्चित्तस्तेनैष प्राणमायाति प्राणस्तेजसा युक्तः सहात्मना यथा संकल्पितं लोकं नयति अत्र स्पष्टमस्ति खलु सहात्मना यथा संकल्पितं लोकं नयति नाम संकल्पानुसारमेव लोकान्तरगमनम् इति अन्ते भावनाविशेषः वर्तते इति स्पष्टं वदति श्रुतिः इति चैवमादिश्रुतिभ्यः तृणजलूका निदर्शनाच्च तृणजलूका निदर्शनम् अस्माभिः चिन्तितं खलु पूर्वं तृणं यदा जहाति तदा उत्तरं तृणं स्पृशन्नेव त्यजति सम्यक् एवमेव तृणजलूकान्यायवत् प्रकृतेऽपि भवति भावनाविशेषरूपेण अग्रिमं जन्म स्वीकरिष्यन्नेव अत्र प्राचीनं पुरातनं देहं त्यजति भवतु प्रत्ययास्त्वेते स्वरूपानुवृत्तिं मुक्त्वा किमन्यत् प्रायणकाले भावी भावनाविज्ञानम् अपेक्षेरन् भावनाज्ञानं तु अपेक्षते इदानीम् उपासना नाम किञ्चित् कालम् उपासनां कृत्वा यदि स्थापितं तर्हि एतदतिरिच्य किञ्चित् भावनाविशेषम् उत्पादयति उपासना इति वक्तव्यम् उपासनाजन्यम् अपूर्वं किञ्चित् भावनाविशेषम् उत्पादयति इत्यादिकं वक्तव्यं तदपेक्षया तद्भवति वा न वा इत्यपि अस्माकं नास्ति इदानीं प्रत्ययान्तरस्य आधिक्यम् आगच्छन् इदानीं किञ्चित् कालं गणपतेः उपासनां कृतवान् अनन्तरं तत् त्यक्त्वा जडभरतवत् किञ्चित् हरिणीम् आदाय तामेव उपास्ते तदा किं भवति हरिणीजन्म एव भवति अतः यावज्जीवं प्रत्ययावृत्तिं यदा करोति तर्हि अन्त्यभावना उपासना एव इति वक्तुं शक्यते उपासनां कुर्वन् कुर्वन् भवति खलु एतादृशप्रत्ययः एव चर्मकालभावि भावना तादृशभावनारूपेण अग्रिमं जन्म स्वीकरिष्यन् अयं देहं त्यजति इति वक्तुं युक्तम् सम्यक् तस्मात् ये प्रतिपत्तव्यफलभावनात्मकाः प्रत्ययाः तेषु आप्रायणादावृत्तिः
प्रतिपत्तव्यफलभावनात्मकाः नाम किञ्चित् फलोद्देशेन नाम किञ्चित् फलमुद्दिश्य उपासनानि यानि सन्ति तेषाम् आप्रायणादावृत्तिः इत्येव युक्तं तथा च श्रुतिः स यावत् क्रतुः अस्माल्लोकात् प्रैति स यावत् क्रतुः अस्माल्लोकात् प्रैति नाम क्रतुः इत्युक्तौ क्रतुः अत्र उपासनापरः एवञ्च क्रतुं कुर्वन्नेव उपासनां कुर्वन्नेव अस्मात् लोकात् प्रेतो भवति अग्रे लोकान्तरे गच्छति प्रैति इति प्रायणकालेऽपि प्रत्ययानुवृत्तिं दर्शयति स्मृतिरपि यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः इति अस्ति भगवद्गीतायां स्पष्टं वर्तते आप्रायणं कर्तव्यमिति किञ्च प्रयाणकाले मनसाचलेन बुद्ध्या युक्तो योगबलेन चैव इति भगवद्गीतायाम् अनन्तरमपि प्रयाणकाले इति स्पष्टं तत्र उक्तं मनसाचलेन मां भक्त्या ध्यायन्तः इति तत्र वर्तते इति च सोऽन्तवेलायाम् एतत्त्रयं प्रतिपद्यते इति च मरणवेलायां कर्तव्यविशेषं दर्शयति सोऽन्तवेलायाम् एतत्त्रयं प्रतिपद्यते इति इयं श्रुतिः अग्रे आगच्छति तत्र पश्यामः एवञ्च अन्तवेलायां तत्र अक्षितमसि अच्युतमसि हविर्दानमसि इति आगच्छति तदन्यत्र पश्यामः एवञ्च अन्तवेलायाम् उपासनां कुर्वन्नेव सः लोकान्तरं गच्छति इति च मरणवेलायां कर्तव्यशेषं दर्शयति तत्र इदमपि भवति अग्नेनये सुपथाराये अस्मान् विश्वान् देव वयुनानि विद्वान् योध्यस्मज्जुहुराणवेनो भूयिष्ठान् तेन मुक्तिं विधेम इति वर्तते तत्र मरणकाले अग्निं प्रार्थयति हे अग्ने मया आजन्म बहु कर्म कृतं तत्सर्वं कर्म भवान् जानासि खलु अतः तत् स्मृत्वा कर्म मां भवत्समीपं नया इति अग्ने नया इति प्रार्थनां करोति अनेन किं ज्ञायते तदा कृतस्य सर्वस्यापि स्मरणम् अपेक्षते स्मरणार्थं च यावज्जीवं प्रत्ययावृत्त्यभ्यासः अपेक्षते एवञ्च अन्ततो गत्वा किम् आगतं यावज्जीवम् उपासना कर्तव्या इति फलानाम् उपासनानाम् अभ्युदयफलकानाम् उपासनानां परिमितिः मरणपर्यन्तकालः भवतु तदधिगमे उत्तरपूर्वकयोर्श्लेषविनाशो तद्व्यपदेशात् एतावत्पर्यन्तं तृतीयशेषः समाप्तः नाम साधनविषयकः विचारः समाप्तः अतः गतस्तृतीयशेषः इति अग्रे आरम्भं करोति आचार्यः अनन्तरं फलविषयकः विचारः आरभ्यते तत् अग्रिमे पश्यामः भवतु यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्कां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्